यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधु

ीन् शिङ्ग् वसुदे वसुतन्देव सचाडूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णौ वन्दे जगद्गुरु जय श्रीकृष्ण ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमदशाखम् अश्वत्थं प्रौरव्ययम् छन्दांसि यस्य पर्णानि यस्तो वेद सेदवित् अध स्वोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते ो न ना चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदन्तत्परिमार्गितव्यै यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणि निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वे विमुक्ता सुखदुःखसञ्जये गच्छन्त्यमूढा पदमप्ययन्तसयते सूर्यो न स न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांसो जीवलोके जीवभूतः सनातनः मनषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरञ्ज्यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वै तानि संयाति वायुर्गन्धानि वासया श्रोत्रं चक्षुस्पर्शनञ्च रसनं घ्राणमेव च अधिष्ठाय मनस्सायु नुपसेवते उत्क्रामन्तं स्थितौ वापि गुञ्जानौ वा गुणान्वितम् विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितम् य तन्तोप्यकृतात्मानो नैनं पश्यन्त्य चेतसह यदा दित्यगतन्ते जो जगद्भासयते खिलम् यत्चंद्रमसि चन्द्रमसियत्साग्नौ तते जो विद्धिमामकम् गामा विश्यच भूतानि धारयाम्यहमोजसा पुष्णामि चौ सदि सर्वास् सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिना देहमाश्रितः प्राणापानसमायुक्तः म्यन्न चतुर्विधम् सर्वस्य चाहं हृदि सन्निवष्टो मत्तस्मृतर्ज्ञानमपोहनञ्च वेदैस्सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च भूतानि ऊटस्थोक्षर उच्यते उत्तमः पुरुषस्त्वन्यपरमात्मेत्युदारितः यो लोकत्रयमाविश्य विवर्तव्यय यस्मात् अक्षरमतीतोहं अक्षरादपि च उत्तमः अतोस्मि लोके भेदचप्रथितः पुरुषोत्तमः यो मामेवमसंमूधो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगे संसच्चिदानन्दं वासुदेवं व्रजप्रियम् संस्थापकौ वीरं कृष्णौ वन्दे जगद्गुरुं वन्दे जगद्गुरुं श्रीकृष्णद्गुरु श्रीगुरुचरण सरोजरज निजमनुमुकुरु सुधारिनौ रघुवर विमलजसु जोदाय कुबलचारी बुद्धिहीन तनुजानके सुमिर पवन कुमार बलबुद्धि विद्या मोहि हर कले सविकार जय हनुमान ज्ञान सागर, जय कपि सति हुलोकौ जागर रामदूत अतुलित बल धामा अञ्जलि पुत्र पवन नामा महा वीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन परन विराज सुबेसा कानन कुंडल पुंचित केसा हाथ वज्र औ ध्वजा विराजे कांधे मूज जने साजे शंकर सुवन केसरी नंदन तेज प्रताप ममा जगवन्दन विद्यावान गुनी अति चातुर राम काज करिबे को आग, प्रभु चरित्र सुनिवे को रसिया, राम लखन सीता धरिही सी दिखावा धरि लंक जरावा भीम रूप धरि असुर संहारे रामचंद्र के काज सवारे लाय सजीवन लखन जियाए श्री रघुबीर हर शिवर लाए रघुपति की नी बहुत बड़ाई तुम मम प्रिय भरत भाई सहस तुम रोजस गावे अस कहि श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनिसा नारद सारद सहित अहिसा जम कुबेर दिक्पाल जहाते कवि कोविद विद सके कै कहाते की राम मिलाय दीना तुमरो मंत्र विभीषण माना लंकेश्वर है सब जग जाना जुग सहस्र जो जन परी जोता मधुर जानु जानू मुद्रिका मेली मुखमाही गए अचरज जनि दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे ते, ते राम द्वारे तुम रखवा भूतन आज्ञा बिनु पैसारे सब सुखला है तुम्हारी सरना तुम तुम्हार रक्षक काहू को डरना आपन तेज संहारो आपे तीनों लोक हाँकते कांपे भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे रोग हरे सब पीरा जपत निरंतर हनुमत वीरा संकट ते तेजस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे चारों जुग पर ताप तुम्हारा है पर जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसा तुम्हारे पासा सदा रहो रघुपति के दासा तुम्हारे भजन राम को पावे जन्म जन्म के दुख बिसरावे अंतकाल रघु पुर जाई जहाँ जन्म हरि भक्त कहा देवता चित्तन धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल वीरा जय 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 हनुमान गुसाई कृपादेव कि सत् पाठ कर को छूट महा सुख महासुखो जो यह पढ़े हनुमान चलीसा य सिद्धि साखी गौरीसा तुलसीदास सदा हरिचेरा की जय नाथ हृदय महडेरा पवन तनय संकट हरणा रूप राम लखन सीता सहित हृदय सुर भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय